ओम श्री गणेशाय नमः। श्री गोविंद देवाष्टकम् जांबून दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन संभजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण शीधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगंडार्पित गंड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रुवल्गनेरुन्मदयन्कुलस्त्रीर्गोविंद देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्यभरः सितोश्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविंद देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविंद देवः शरणं ममास्तु। गोविंद देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविंद देवः शरणं ममास्तु। जांबून दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन संभजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण शीधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगंडार्पित गंड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रुवल्गनेरुन्मदयन्कुलस्त्रीर्गोविंद देवः शरणं ममास्तु।
दूरे स्थितास्ता मुरली निनादेह स्वसौर भैर्मोद्रित कर्णपाली नासारुधोहाद् गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरेह सितोश्री रूपानुरागाम्बुनिधि प्रकाशेह सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कलपद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्यानृणां लोलुपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचनकोणशीधु प्राप्त्यै पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पितगण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादेः स्वसौरभैर्मोद्रित कर्णपाली नासारुधोहाद् गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीन लावण्य भरेह सितोश्री रूपानुरागाम्बुनिधि प्रकाशेह सतश्चमत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कलपद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्
गोविंद देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्यानृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचनकोणशीधु प्राप्त्यै पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पितगण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीनलावण्यभरः सितौ श्री रूपानुरागाम्बुनिधि प्रकाशः सतश्च मत्कारवतः प्रकुर्वन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविंद देवः शरणं ममास्तु। गोविंद देवाष्टकमेतदुच्चैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्यानृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचनकोणशीधु प्राप्त्यै पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पितगण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु।
दूरे स्थितास्ता मुरली निनादेह स्वसौर भैर्मोद्रित कर्णपाली नासारुधोहाद् गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरहे सितोश्री रूपानुरागाम्बुनिधि प्रकाशहे सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत् ङ्गीकर्णोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपा प्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजिमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्या नृणां लोलुपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सीधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः स्वसौरभैर्मोद्रितकर्णपालीः नासारुधोहाद् गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीन लावण्य भरहे सितोश्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकर्णोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपा प्रवाहैर्
गोविंद देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लो लुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सीधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगंडार्पित गंड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविंद देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्यभरः सितोश्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुर्वन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविंद देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविंद देवः शरणं ममास्तु। गोविंद देवाष्टकमेतदुच्चैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविंद देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराजमुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लो लुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सीधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगंडार्पित गंड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविंद देवः शरणं ममास्तु।
दूरे स्थितास्ता मुरली निनादेह स्वसौरभैर्मुद्रित कर्णपाली नासारुधोहाद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरेह सितोश्री रूपानुरागाम्बुनिधि प्रकाशेह सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजिमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्या नृणां लोलुपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचनकोणशीधु प्राप्त्यै पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पितगण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहाद्गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीन लावण्य भरेह सितोश्री रूपानुरागाम्बुनिधि प्रकाशेह सतश्चमत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः
तममज्जयन्नेव कृपा प्रवाहेर गोविंद देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्या नृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्यभरः सितौ श्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुर्वन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्चैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपा प्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्या नृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु।
दूरे स्थितास्ता मुरली निनादे स्वसौर भैर्मोद्रित कर्ण पाली नासारुधोहाद गत एव कर्षन गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरहे सितोस्त्री रूपानुरागाम्बुनिधि प्रकाशहे सतश्च मत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत् ङ्गीकर्णोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपा प्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजिमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्या नृणां लोलुपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सीधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः स्वसौरभैर्मोद्रितकर्णपालीः नासारुधोहाद् गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीन लावण्य भरहे सितोस्त्री रूपानुरागाम्बुनिधि प्रकाशः सतश्च मत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकर्णोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपा प्रवाहैर्
गोविंद देव शरण ममास्तु। जांबो न दोषणी सविराज मुक्ता माला मणिद्योतिषिखंडकस्य भंग्यानृणां लो लुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन संभजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगंडार्पित गंड भास्वत् ताटंक लोलालक कांति सिक्ते हैं भ्रुवल गनेरुन्मदयन् कुलस्त्री गोविंद देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादे स्वसौरभैर्मुद्रित कर्णपाली नासारुधोहद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरे है सितोस्त्री रूपानुरागाम्बुनिधि प्रकाशे सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीम् गोविंद देवः शरणं ममास्तु। गोविंद देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविंद देवः शरणं ममास्तु। जांबो न दोषणी सविराज मुक्ता माला मणिद्योतिषिखंडकस्य भंग्यानृणां लो लुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन संभजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगंडार्पित गंड भास्वत् ताटंक लोलालक कांति सिक्ते हैं भ्रुवल गनेरुन्मदयन् कुलस्त्री गोविंद देवः शरणं ममास्तु।
दूरे स्थितास्ता मुरली निनादेह स्वसौरभैर्मुद्रित कर्णपाली नासारुधोहद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरेह सितोस्त्री रूपानुरागाम्बुनिधि प्रकाशेह सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजिमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्यानृणां लोलुपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचनकोणशीधु प्राप्त्यै पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पितगण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरली निनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीन लावण्य भरेह सितोस्त्री रूपानुरागाम्बुनिधि प्रकाशेह सतश्चमत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्
गोविंद देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्यहास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटङ्कलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीनलावण्यभरहेसितोश्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुर्वन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविंद देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्चैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराजमुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लोलुपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्यहास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटङ्कलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः
स्वसौरभैर्मुद्रितकर्णपाली नासारुधोहाद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरहसितोस्त्री रूपानुरागाम्बुनिधि प्रकाशहे सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कलपद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बूनदोष्णी सविराजिमुक्ता मालामणिद्योतिषिखण्डकस्य भङ्ग्यानृणां लोलुपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्यहास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन् सम्भजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचनकोणशीधु प्राप्त्यै पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पितगण्डभास्वत् ताटङ्कलोलालककान्तिसिक्तेः भ्रुवल्गनैरुन्मदयन्कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहाद्गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीन लावण्य भरहसितोस्त्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कलपद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्या सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः
शरणं ममास्तु। जाम्बो न दोष्णी सविराज मुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लो लोपयन् दृशः श्री गोविंद देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन संभजतां धियः श्री गोविंद देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविंद देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु। दूरे स्थितास्ता मुरलीनिनादेः स्वसौरभैर्मुद्रितकर्णपालीः नासारुधोहद्गत एव कर्षन् गोविन्द देवः शरणं ममास्तु। नवीनलावण्यभरहेसितोश्री रूपानुरागाम्बुनिधि प्रकाशः सतश्च मत्कारवतः प्रकुरवन् गोविन्द देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत्यङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्चैः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु। जाम्बो न दोष्णी सविराजमुक्ता माला मणिद्योतिषिखण्डकस्य भंग्यानृणां लो लोपयन् दृशः श्री गोविन्द देवः शरणं ममास्तु। कपोलयोः कुण्डललास्य हास्य छवीच्छिटा चुम्बितयोर्युगेन सम्मोहयन संभजतां धियः श्री गोविन्द देवः शरणं ममास्तु। स्वप्रेयसी लोचन कोण सिधु प्राप्ते पुरोवर्ति जने क्षणेन भावं कमप्युद्गमयन् बुधानां गोविन्द देवः शरणं ममास्तु। वाम प्रगण्डार्पित गण्ड भास्वत् ताटंकलोलालकान्ति सिक्तेः भ्रूवल्गनेरुन्मदयन् कुलस्त्रीर्गोविन्द देवः शरणं ममास्तु।
दूरे स्थितास्ता मुरली निनादेह स्वसौर भैर्मोद्रित कर्णपाली नासारुधोहाद्गत एव कर्षन् गोविंद देवः शरणं ममास्तु। नवीन लावण्य भरह सितोस्त्री रूपानुरागाम्बुनिधि प्रकाशः सतश्चमत्कारवतः प्रकुरवन् गोविंद देवः शरणं ममास्तु। कल्पद्रुमाधो मणिमन्दिरान्तः श्रीयोगपीठाम्बुरुहास्ययास्वम् उपासयस्तत्र विदोऽपि मन्त्रैर्गोविन्द देवः शरणं ममास्तु। महाभिषेकक्षण सर्ववासो लङ्कृत ङ्गीकरणोच्छलन्त्यां सर्वाङ्गभासा कुलयस्त्रिलोकीं गोविन्द देवः शरणं ममास्तु। गोविन्द देवाष्टकमेतदुच्यः पठेत्तदीयाङ्घ्रिनिवीष्टवीर्यः तममज्जयन्नेव कृपाप्रवाहैर्गोविन्द देवः शरणं ममास्तु।